श्रीगणनाथस्तोत्रम् गर्भ उवाच नमस्ते गणनाथाय ब्रह्मणे ब्रह्मरूपिणे अनाथाना प्राणाथाय विघ्नेशाय नमो नमः ज्येष्ठराजाय देवाय देव मूर्तये अनादये परेशाय चादिपूज्याय ते नमः सर्वपूज्याय सर्वेषां सर्वरूपाय ते नमः सर्वादये परब्रह्मन् सर्वेशाय नमो नमः गजाकारस्वरूपाय गजाकारमयाय ते गजमस्तकधाराय गजेशाय नमो नमः आदिमध्यान्तभावाय आनन्दपतये नमः आदिमध्यान्तहीनाय वादिमध्यान्तगायते सिद्धिबुद्धिप्रदात्रे च सिद्धिबुद्धिविहारिणे सिद्धिबुद्धिमयायैव ब्रह्मेशाय नमो नमः शिवाय शक्तये चैव विष्णवे भानुरूपिणे मायिनाम् माय यानाथ मोहदाय नमो नमः किं स्तौमि त्वां गणाधीश यत्र परे योगिनः शान्तिमापन्ना अत प्रणमाम्यहं रक्ष मां दर्भदुःखात्मं त्वामेव जन्म मृत्यूविन वै इति श्री प्रियमनमुले महापुराणे नवमखंडे श्रीगणनाथ स्तोत्रम आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल ऐकून प्रेस करा धन्यवाद